अथ सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैढूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सव्यङ्गजालं निदेशनानां विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः तदश्च वैश्माद्रिचन्द्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नापि समाहितानि मयेन साक्षादिव निर्मितानि महीतरे सर्वगुणोत्तराणि तदश्च लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छजतिरमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोर्यपश्चात्मबलानुरूपं गृहोत्तमं च प्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारी प्रवेकैरिव दीप्यमानं तटिद्भिरम्बोदवदर्च्यमानं हंसप्रवेकैरिव वाह्यमानं श्रियायुतं खे सुकृतां विमानं यथा नगाग्रं बहुधातु चित्रं यथा नभश्च ग्रहचन्द्रचित्रं तदर्शयुक्ते कृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा मनोहरं काञ्चनचारुरूपं शैलाकृता वृक्षवितानपूर्णा पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकविस्तत्र महाविमानं कृताश्च वैढूर्यमया विहङ्गाः रूप्यप्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भाङ्क्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानास्तु गजास्तु हस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृतासु हस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इत्येव तद्गृहमविगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततस्ततां कपिरभिपत्य पूजितां चरन्पुरीं दशमुखबाहुपादितां अदुष्टतां जनकसुतां सुपूजितां सुदुःखितः पतिगुणवेगवर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुष प्रविचरतो महात्मनः।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे 7मः सर्गः।